ఓం యం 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 యక్షరూపం దశదిశి విదితం భూమికంపాయమానం శం శం శంహారమూర్తిం శిరముకుటజటాశేఖరం చంద్రబింబ్యం దం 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 దీర్ఘకాయం భృకుననఖముఖం కృద్భరోమం కరాళం పం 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 పాపనాశం ప్రణమత శతతం భైరవం శత్రపాలం రం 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 రక్తవర్ణం కటికటిటటనుం తీక్ష్ణదంష్టాకరాళం ఘం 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 ఘోషఘోషం ఘగ ఘగ घटितं घर्जरं घोरनादं कं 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 कालप्राशं दशदिशं ज्वालितं कामदाहं तं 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 दिव्यदेहं प्रणमत शततं भैरवं क्षत्रपालं लं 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 वदन्तं ललितं दीर्घजिव्याकरालं धूम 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 धूम्रवर्णं स्फुटविकटमुखं भास्करं भीमरूपं रुं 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 रुन्दमालं रवितमनयतं ताम्रनेत्रं करालं नं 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 नग्नभूषं प्रणमत शततं भैरवं क्षत्रपालं भं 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 भायुवेगं नटजनसदयं ब्रह्मसारं परान्तं खं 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 खड्गहस्तं त्रिभुवनविलयं भास्करं भीमरूपं चं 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 चलित्वा चलचलचलितं प्यालितं भूमिचक्रं मं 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 मायुरूपं प्रणमत शततं भैरवं क्षत्रपालं शं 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 शङ्खहस्तं शिखरधवलं मोक्षसम्पूर्णतेजं मं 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 महन्तं कुलमकुलकुलं मन्त्रगुप्तं सुनित्यं यं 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 भूतनाथं किलिकिलिकिलितं बालकेलिप्रधानम् ऐं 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 अन्तरिक्षं प्रणमत शततं भैरवं क्षत्रपालं हं खं खं खड्गवेगं विषमरतमयं कालकालं करालं हं खं खं क्षिप्रवेगं दह दह दहनं तप्तसन्दीप्यमानं हुं हुं हुंकारनादं प्रकटितगहनं गर्जितं भूमिकम्पं भं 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 भाललीलं प्रामत शततं भैरवं क्षत्रपालं शं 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 सिद्धियोगं सकलगुणमुखं देवदेवप्रसन्नं पं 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 पद्मनाभं हरिहरमयनं चन्द्रसूर्याग्निनेत्रम् ऐं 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 ऐश्वर्यानाथं शततभयहरं प्रूफदेवस्वरूपं रुं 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 रुद्ररूपं प्रणमत शततं भैरवं क्षत्रपालं हं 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 हंसयानं हसितकलहकं मुक्तयोऽट्टहासं धम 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 नेत्ररूपं शिरमुकुटजटाबन्धबन्धाग्रहस्तं तं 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 टङ्करानादं तिदशललतलं कामगर्भप्रहारं भुं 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 भूतनाथं प्रणमत शततं भैरवं क्षत्रपालम्। ओ